उत्तमस्कन्धः अथ सप्तचत्वारिंशोऽध्यायः 47th chapter from sloka 23. उद्धव उवाच भूयोऽयं स्वपूर्णार्था भवत्यो लोकपूजिताः देवी भगवती आसामित्यर्पितं मनः व्रततपोः जपस्वाध्याय संयमैः विविधैश्चान्ये कृष्णे भक्तिर्हि साध्यते भगवत्युत्तम श्लोके भवती विरनुत्तमा प्रवर्तिता दिष्ट्या मुनीनामपि दुर्लभा पुत्रान् पतीन् देहान् स्वजनान् भवनानि च वृणीत यूयं यत् कृष्णाख्यं पुरुषं परम् पुत्रान् पतीन् देहान् स्वजनान् भवनानि च हित्वा वृणीत यूयं यत् कृष्णाख्यं पुरुषं परम् आत्मभावोऽधिकृतः भवति नामधोक्षजे महाभागो महान् मे अनुग्रह कृतः यथा प्रिय संदेशो भवतीनां सुखावहः आगतो भद्राहं भर्तूरहस्करः भगवानुवाच
श्रीभगवानुवाच श्रीभगवानुवाच भवतीनां वियोगो हि सर्वात्मना क्वचित् भवतीनां वियोगो मे नहि सर्वात्मना क्वचित् भवतीनां वियोगो मे नहि सर्वात्मना क्वचित् भूतानि भूतेषु कं वायुमग्निर्जलं मही यथा भूतानि भूतेषु कं वायुमग्निर्जलं मही यथा भूतानि भूतेषु कं वायुमग्निर्जलं मही तदाहं च मनः प्राणभूतेन्द्रियगुणाश्रयः तथाहं च मनः प्राणभूतेन्द्रियगुणाश्रयः तथाहं च मनः प्राणभूतेन्द्रियगुणाश्रयः श्रीभगवानुवाच भवतीनां वियोगो मे नहि सर्वात्मना क्वचित् यथा भूतानि भूतेषु कं वायुमग्निर्जलं मही तथाहं च मनः प्राणभूतेन्द्रियगुणाश्रयः आत्मन्येवात्मनात्मानं सृजेऽहन्यनुपालये आत्मन्येवात्मनात्मानं सृजेऽहन्यनुपालये आत्मन्येवात्मनात्मानं सृजेऽहन्यनुपालये आत्मायानुभावेन भूतेन्द्रियगुणात्मना आत्ममायानुभावेन भूतेन्द्रियगुणात्मना आत्ममायानुभावेन भूतेन्द्रियगुणात्मना आत्मन्येवात्मनात्मानं सृजेऽहन्यनुपालये आत्ममायानुभावेन भूतेन्द्रियगुणात्मना ज्ञानमयः शुद्धो व्यतिरिक्तो गुणान्वयः आत्मा ज्ञानमयः शुद्धो व्यतिरिक्तो गुणान्वयः आत्मा ज्ञानमयः शुद्धो व्यतिरिक्तो गुणान्वयः स्वप्नजागर्भिः मायावृत्तिभिरीयते सुषुप्तिस्वप्नजागृद्भिः मायावृत्तिभिरीयते सुषुप्तिस्वप्नजागृद्भिः मायावृत्तिभिरीयते आत्मा ज्ञानमयः शुद्धो व्यतिरिक्तो गुणान्वयः सुषुप्तिस्वप्नजागृद्भिः मायावृत्तिभिरीयते इन्द्रियार्थान् ध्यायेत मिषा स्वप्नवरुत्थितः येनेन्द्रियार्थान् ध्यायेत मृषा स्वप्नवदुत्थितः येनेन्द्रियार्थान् ध्यायेत मृषा स्वप्नवदुत्थितः निरुध्यात् इन्द्रियाणि विनिद्रः प्रत्यपद्यत निरुध्यादिन्द्रियाणि विनिद्रः प्रत्यपद्यत तन्निरुध्यादिन्द्रियाणि विनिद्रः प्रत्यपद्यत येनेन्द्रियार्थान् ध्यायेत मृषा स्वप्नवदुत्थितः तन्निरुध्यादिन्द्रियाणि विनिद्रः प्रत्यपद्यत तदन्तः समाम्नायो योगः साङ्ख्यं मनीषिणाम् एकदन्तः समाम्नायो योगः साङ्ख्यं मनीषिणाम् एकदन्तः समाम्नायो योगः साङ्ख्यं मनीषिणाम् तपोदमः सत्यं समुद्रान्ता इवापगाः यागस्तपोतमः सत्यं समुद्रान्ता इवापगाः यागस्तपोतमः सत्यं समुद्रान्ता इवापगाः एकदन्तः समाम्नायो योगः साङ्ख्यं मनीषिणाम् यागस्तपोतमः सत्यं समुद्रान्ता इवापगाः यत्त्वहं भवतीनां दूरे वर्ते प्रियो दृशाम् यत्त्वहं भवतीनां मे दूरे वर्ते प्रियो दृशाम् यत्त्वहं भवतीनां मे दूरे वर्ते प्रियो दृशाम् सन्निकर्षार्थम् अनुध्यानकाम्यया मनसः सन्निकर्षार्थम् अनुध्यानकाम्यया
मनसस्तन्निकर्षार्थं ध्यानकाम्यया यत्त्वहं भवतीनां वै दूरे वर्ते प्रियो दृशात् मनसस्तन्निकर्षार्थं ध्यानकाम्यया यथा दूरचने पृष्ठे मन आविश्य वर्तते दूरचने पृष्ठे मन आविश्य वर्तते यथा दूरचने पृष्ठे मन आविश्य वर्तते गोचन तथा चेतः सन्निकृष्टेक्षि गोचरे स्त्रीणां च तथा चेतः सन्निकृष्टेक्षि गोचरे स्त्रीणां च तथा चेतः सन्निकृष्टेक्षि गोचरे दूरचरे पृष्ठे मन आविश्य वर्तते स्त्रीणां च तथा चेतः सन्निकृष्टेक्षि गोचरे मय्यावेश्य मनकृत्स्नं विमुक्ता शेषवृत्तियत् मय्यावेश्य मनकृत्स्नं विमुक्ता शेषवृत्तियत् मय्यावेश्य मनकृत्स्नं विमुक्ता शेषवृत्तियत् अनुस्मरन्त्यो मां नित्यम् अचिरात् माम् उपैष्यथ अनुस्मरन्त्यो मां नित्यमचिरात् मामुपैष्यथ अनुस्मरन्त्यो मां नित्यमचिरात् मामुपैष्यथ मय्यावेश्य मनकृत्स्नं विमुक्ता शेषवृत्तियत् अनुस्मरन्त्यो मां नित्यमचिरात् मामुपैष्यथ मया क्रीडता रात्र्यावनेऽस्मिन् व्रज आस्थिताः मया क्रीडता रात्र्यावनेऽस्मिन् व्रज आस्थिताः मया क्रीडता रात्र्यावनेऽस्मिन् व्रज आस्थिताः रासा कल्याण्यो मा कुर्वद्वीर्यचिन्तया लब्धरासा कल्याण्यो मा कुर्वद्वीर्यचिन्तया लब्धरासा कल्याण्यो मा कुर्वद्वीर्यचिन्तया मया क्रीडता रात्र्यावनेऽस्मिन् व्रज आस्थिताः लब्धरासा कल्याण्यो मा कुर्वद्वीर्यचिन्तया उवाच श्रीशुक उवाच एवं प्रियतमादिष्टमाकर्ण्य व्रजयोषितः एवं प्रियतमादिष्टमाकर्ण्य व्रजयोषितः एवं प्रियतमादिष्टमाकर्ण्य व्रजयोषितः ऊचुः उद्धवं प्रीताः तत्सन्देशागतस्मृतिः आहूचुः उद्धवं प्रीताः तत्सन्देशागतस्मृतिः आहूचुः उद्धवं प्रीताः तत्सन्देशागतस्मृतिः श्रीशुक उवाच एवं प्रियतमादिष्टमाकर्ण्य व्रजयोषितः आहूचुः उद्धवं प्रीताः तत्सन्देशागतस्मृतिः गोप्य ऊचुः त्याहितो हतः कन्नो यदूनां सानुबोधकृत् इष्ट्याहितो हतः कंसो यदूनां सानुबोधकृत् इष्ट्याहितो हतः कंसो यदूनां सानुबोधकृत् लब्धकल्वार्तैः कुशल्यास्ते च्युतोऽधुना इष्ट्यास्ते लब्धधर्मार्थे कुशल्यास्ते च्युतोऽधुना इष्ट्यास्ते लब्धधर्मार्थे कुशल्यास्ते च्युतोऽधुना गोप्यवोचुः इष्ट्याहितो हतः कंसो यदूनां सानुबोधकृत् इष्ट्यास्ते लब्धधर्मार्थे कुशल्यास्ते च्युतोऽधुना चित्कदाग्रजः सौम्य करोति पुरयोषिता कच्चिद्गदाग्रजः सौम्य करोति पुरयोषिता कच्चिद्गदाग्रजः सौम्य करोति पुरयोषिता न स्निग्धसव्रीड सौदारे क्षणार्चितः प्रीतिं न स्निग्धसंव्रेडः सोदारे क्षणार्चितः प्रीतिं न स्निग्धसंव्रेडः सोदारे क्षणार्चितः
कचिद्वदाग्रजः सौम्य करोति पुरयोषिता प्रीतिं न स्निग्धसम्प्रीडः सोदारेक्षणार्चितः संप्रतिविशेषज्ञः प्रियश्च वरयोषिता प्रतिविशेषज्ञः प्रियश्च वरयोषिता कथं प्रतिविशेषज्ञः प्रियश्च वरयोषिता बध्येत तद्वाक्यैः विप्रमेषानुभाजितः नानुबध्येत तद्वाक्यैः विप्रमेष्टानुभासितः नानुबध्येत तद्वाक्यैः विप्रमेष्टानुभासितः कथं प्रतिविशेषज्ञः प्रियश्च वरयोषितां नानुबध्येत तद्वाक्यैः विप्रमेष्टानुभासितः स्मरति नः साधो गोविन्दप्रस्तुते क्वचित् स्मरति नः साधो गोविन्दप्रस्तुते क्वचित् अविस्मरति नः साधो गोविन्दप्रस्तुते क्वचित् मध्ये पुरस्त्रीणां ग्राम्या स्वैरकथान्तरे गोष्ठी मध्ये पुरस्त्रीणां ग्राम्या स्त्रीरकथान्तरे गोष्ठी मध्ये पुरस्त्रीणां ग्राम्या स्त्रीरकथान्तरे अविस्मरति नः साधो गोविन्दप्रस्तुते क्वचित् गोष्ठी मध्ये पुरस्त्रीणां ग्राम्या स्त्रीरकथान्तरे निशा स्मरति यासु तदा प्रियाभिः किं निशा स्मरति यासु तदा प्रियाभिः किं निशा स्मरति यासु तदा प्रियाभिः वृन्दावने कुमुदकुन्द शशाङ्करम्ये वृन्दावने कुमुदकुन्दशशाङ्करम्ये वृन्दावने कुमुदकुन्दशशाङ्करम्ये वनचरणनूपुररासगोष्ठ्याम् रेमे क्वनचरणनूपुररासगोष्ठ्या रेमे क्वनचरणनूपुररासगोष्ठ्या अस्माभिरीडितमनोज्ञ कथः कदाचित् अस्माभिरीडितमनोज्ञकथः कदाचित् अस्माभिरीडितमनोज्ञकथः कदाचित् प्राप्यं दृशा स्मरति यासु तदा प्रियाभिः वृन्दावने कुमुदकुन्दशशाङ्करम्ये रेमे क्वनचरणनूपुररासगोष्ठ्या अस्माभिरीडितमनोज्ञकथः कदाचित् अप्येष्यति हदाशार्हः अभ्येष्यति हदाशार्हः अभ्येष्यति हदाशार्हः स्वकृतया शुचा तप्ता स्वकृतया शुचा तप्ता स्वकृतया शुचा सञ्जीवयन्मुनो गात्रैः सञ्जीवयन्नुनो गात्रैः सञ्जीवयन्नुनो गात्रैः यथेन्द्रो वनमम्बुदैः यथेन्द्रोवनमम्बुदैः यथेन्द्रोवनमम्बुदैः अभ्येष्यति हदाचार्यः तप्ता स्वकृतया शुचा सञ्जीवयन्नुनो गात्रैः यथेन्द्रोवनमम्बुदैः कृष्णैः आयाति राज्यो हताहितः कृष्णैः आयाति प्राप्तराजो हताहितः कस्मात् कृष्णैः आयाति प्राप्तराजो हताहितः नरेन्द्रकन्या उद्वाह्य प्रीतः सर्वसुहृद्वृतः नरेन्द्रकन्या उद्वाह्य प्रीतः सर्वसुहृद्वृतः नरेन्द्रकन्या उद्वाह्य प्रीतः सर्वसुहृद्वृतः कस्मात् कृष्ण इह आयाति प्राप्तराज्यो हताहितः नरेन्द्रकन्या उद्वाह्य प्रीतः सर्वसुहृद्वृतः बिल्वनो गोभिरन्याभिर्वा महात्मनः अस्माभिर्वनो गोभिरन्याभिर्वा महात्मनः किमस्माभिर्वनो गोभिरन्याभिर्वा महात्मनः कामस्य क्रियेतार्थकृतात्मनः
मनः श्रीपतेराब्धकामस्य क्रियेतार्थकृतात्मनः श्रीपतेराब्धकामस्य क्रियेतार्थकृतात्मनः किमस्माभिर्मनो गोभिरन्याभिर्भावहात्मनः श्रीपतेराब्धकामस्य क्रियेतार्थकृतात्मनः सौख्यं हि नैराश्यं स्वैरिण्यप्याह पिङ्गळा सौख्यं हि नैराश्यं स्वैरिण्यप्याह पिङ्गळा परं सौख्यं हि नैराश्यं स्वैरिण्यप्याह पिङ्गळा जानतीनां न कृष्णे तथाप्याशादुरत्यया जानतीनां न कृष्णे तथाप्याशादुरत्यया तज्जानतीनां न कृष्णे तथाप्याशादुरत्यया परसौख्यं हि नैराश्यं स्वैरिण्यप्याह पिङ्गळा तज्जानतीनां न कृष्णे तथाप्याशादुरत्यया सहेत संत्यक्तुम् उत्तमश्लोकसंविदम् सहेत संत्यक्तुम् उत्तमश्लोकसंविदम् कौत्सहेत संत्यक्तुम् उत्तमश्लोकसंविदम् मनुष्यतोऽपि यस्य स्वीः अङ्गानक्ष्यवते क्वचित् निश्चतोऽपि यस्य श्रीः अङ्गान्यवते क्वचित् अनिश्चतोऽपि यस्य श्रीः अङ्गान्यवते क्वचित् कौत्सहेत संत्यक्तुम् उत्तमश्लोकसंविदम् अनिश्चतोऽपि यस्य श्रीः अङ्गानक्ष्यवते क्वचित् भैलवनो देशा गावो वेणुरवायिमे सरिच्छेदवनो देशा गावो वेणुरवायिमे सरिच्छेदवनो देशा गावो वेणुरवायिमे संकर्षण सहायेन कृष्णेन चरिता प्रभो संकर्षण सहायेन कृष्णेन चरिता प्रभो संकर्षण सहायेन कृष्णेन चरिता प्रभो सरिच्छेदवनो देशा गावो वेणुरवायिमे संकर्षण सहायेन कृष्णेन चरिता प्रभो पुनः स्मारयन्ति नन्दगोपसुतं बत पुनः स्मारयन्ति नन्दगोपसुतं बत पुनः स्मारयन्ति नन्दगोपसुतं बत एतैः तत्पदकैः विस्मर्तुं नैव शक्नुमः श्रीनिकेतैः तत्पदैः विस्मर्तुं नैव शक्नुमः श्रीनिकेतैः तत्पदैः विस्मर्तुं नैव शक्नुमः पुनः पुनः स्मारयन्ति नन्दगोपसुतं बत श्रीनिकेतैः तत्पदैः विस्मर्तुं नैव शक्नुमः ललितयोदारः सलीलावलोकनैः ललितयोदाराः सलीलावलोकनैः ललितयोदाराः सलीलावलोकनैः माध्या गिराहृतधियः कथं तं विस्मरामहे माध्या गिराहृतधियः कथं तं विस्मरामहे माध्या गिराहृतधियः कथं तं विस्मरामहे तस्या ललितयोदाराः सलीलावलोकनैः माध्या गिराहृतधियः कथं तं विस्मरामहे नाथा हे रमानाथ व्रजनाथार्तिनाशन हे नाथा हे रमानाथ व्रजनाथार्तिनाशन हे नाथा हे रमानाथ व्रजनाथार्तिनाशन विघ्नमुद्धर गोविन्द गोकुलं वृजिनार्णव अग्नमुद्धर गोविन्द गोकुलं वृजिनार्णवात् अग्नमुद्धर गोविन्द गोकुलं वृजिनार्णवात् हे नाथ हे रमानाथ व्रजनाथार्तिनाशन अग्नमुद्धर गोविन्द गोकुलं वृजिनार्णवात् श्रीहरे नमः श्रीहरे हरे नमः गोविन्दा जीवनस्मरणं गोविन्दा